ॐ श्रीगणेशाय नमः। ॐ श्री दुर्गादेव्यै नमः। ॐ नमश्चण्डिकायै। ॐ श्री दुर्गादेव्यै नमः। ॐ नमश्चण्डिकायै। द्वितीयोऽध्यायः विनियोगः। ॐ मध्यमचरित्रस्य विष्णुऋषिः महालक्ष्मीर्देवता उष्णिक्छन्दः शाकम्भरी शक्तिः दुर्गाबीजं वायुस्तत्त्वं यजुर्वेदः स्वरूपं श्रीमहालक्ष्मीप्रीत्यर्थं मध्यमचरित्रपाठे विनियोगः। ध्यानम्। ॐ अक्षस्रक्परशुं गदे सुकुलिशं पद्मं धनुष्कुण्डिकां दण्डं शक्तिमसीं च चर्मजलजं घण्टां सुराभाजनं शूलं पाशसुदर्शने च ददते हस्ते प्रसन्नाननां सेवे शौरिवमर्दिनीमिह महालक्ष्मीं सरोजस्थिता। ॐ ऋषिरुवाच देवासुरमभूद्युद्धं पूर्णसप्तशतं पुरा महिषेऽसुराणामधिपे देवानां च पुरन्दरे तत्रासुरैर्महावीर्यैः देवसैन्यं पराजितं जित्वा च सकलान् देवा निन्द्रो भून्महिषासुरः ततः पराजिता देवाः पद्मयोनिं प्रजापतिं पुरस्कृत्य गतास्तत्र यत्रेष गरुडध्वजौ यथावृतं तयस्तद्वन् महिषासुरचेष्टितं त्रिदशा कथयामासुर देवाभिभवविस्तरं सूर्येन्द्राग्नेर्नीलेन्दूनां यमस्य वरुणस्य च अन्येषां चाधिकारान् स स्वयमेवाधितिष्ठति स्वर्गान्निरकृता सर्वे तेन देवगणा भुवि विचरन्ति यथा मर्त्या महिषेण दुरात्मना एतद्वः कथितं सर्वम् अमरारिविचेष्टितं शरणं वः प्रपन्ना स्मो वदस्तस्य विचिन्त्यताम् इत्थं निशम्य देवानां वचांसि मधुसूदनः चकारः कोपं शम्भुश्च भ्रुकुटीकुटिलाननौ ततोति कोपपूर्णस्य चक्रिणो वदनात् ततः निश्चक्राम महत्तेजो ब्रह्मणः शङ्करस्य च अन्येषां चैव देवानां शक्रादीनां शरीरतः निर्गतं सुमहत्तेजः तच्चैक्यं समगच्छत अतेव तेजसः क्रूटं ज्वलन्तमविपर्वतं ददृशुस्ते सुरास्तत्र ज्वालाव्याप्तदिगन्तरम् अतुलं तत्र तत्तेजः सर्वदेव शरीरजम् एकस्तं तदभून्नारे व्याप्तलोकत्रयं तिषा यदबुच्छाम्भवं तेजः तेन जायत तन्मुखं याम्येन चाभवन् केशा बाहवो विष्णुतेजसा सौम्येन स्तनयोर्युग्मं मध्यं चैन्द्रेण चाभवत् वारुणेन च चङ्गोरु नितम्बस्तेजसा भुवः ब्रह्मणस्तेजसा पादौ तदङ्गुल्योर्कतेजसा वसूनां च कराङ्गुल्यः कौबेरेण च नासिका तस्यास्तु दन्तसम्भूताः प्राजापत्येन तेजसा नयनत्रितयं जज्ञे तथा पावकतेजसा भ्रुवौ च सन्ध्ययोस्तेजः श्रवणावनिलस्य च अन्येषां चैव देवानां सम्भवस्तेजसां शिवा ततः समस्तदेवानां तेजोराशिसमुद्भवां तां विलोक्य मुदं प्रापु भ्रमरा महिषार्दिताः शूलं शूलाद्विनिष्कृष्य तदौ तस्यै पिनाकधृक् चक्रं च दत्तवान् कृष्णः
तमुत्पाद्य स्वचक्रतः शङ्खं च वरुणः शक्तिं ददौ तस्य हुतासनः मारुतो दत्तवांश्चापं बाणपूर्णे तथेषुधे वज्रमिन्द्रसमोत्पाद्य कुलिसादमराधिपः ददौ तस्यै सहस्राक्षो घण्टामैरावतात् गजात् कालदण्डाद्यमो दण्डं पाशञ्चाम्बूपतिर्ददौ प्रजापतिश्चाक्षमालां ददौ ब्रह्मकमण्डलुं समस्तरोमकूपेषु निजरश्मिन् दिवाकरः कालश्च दत्तवान् खड्गं तस्याः शर्म च निर्मलं क्षीरोदश्चामलं हारम् अजरे च तथाम्बरे चूडामणिं तथा दिव्यं कुण्डले कटकानि च अर्धचन्द्रं तथा शुभ्रं केयूरान् सर्वबाहुषु नूपुरौ विमलौ तद्वद ग्रैवेयकमनुत्तमम् अङ्गुलीयकरत्नानि समस्तास्वङ्गुलीषु च अङ्गुलीयकरत्नानि समस्तास्वङ्गुलीषु च विश्वकर्मा तदौ तस्यै परशुं चाति निर्मलम् अस्त्राण्यनेकरूपाणि तथा वेद्यं च दंशनम् अम्लानः पङ्कजां मालां शिरस्यूरसि चापराम् अददज्जलधिस्तस्यै पङ्कजं चातिशोभनं हिमवान् वाहनं सिंहं रत्नानि विविधानि च ददावसोऽन्यं सुरया पानपात्रं धनाधिपः शेषश्च सर्वनागेशो महामणिविभूषितं नागहारं ददौ तस्यै दत्ते यः पृथिवीमिमाम् अन्यैरपि सुरैर्देवी भूषणैरायुधैस्तदा सम्मानिदाननादोच्चै साट्टहासं मुहुर्मुहुः तस्या नादेन घोरेण कृष्णमापूरितं नभः अमायतातिमहता प्रतिशब्दो महानभूत् चक्षुः सकला लोकाः समुद्राश्च सकम्पिरे चचाल वसुधा चेलुः सकलाश्च महीधराः जयेति देवाश्च मुदा तामूचु सिंहवाहिनीं तुष्टुभूर्मुनयश्चैनां भक्तिनम्रात्ममूर्तयः दृष्ट्वा समस्तं संक्षुब्धं त्रैलोक्यममरारयः सन्नद्धाखिलसैन्यास्ते समुत्तस्थुरुदायुधाः आकिमेतदिति क्रोधात् आभाष्य महिषासुरः अभ्यधावदतं शब्दम् अशेषैरसुरैर्वृतः सतदर्श ततो देवीं व्याप्तलोकत्रयं तुषा पादाक्रान्त्या नतभुवं किरीटोल्लिखिताम्बरां क्षोभिताशेषपातालं धनुर्ज्यानिष्वनेन ताम् दिशो भुजसहस्रेण समन्ताद्व्याप्य संस्थितां ततः प्रवावृते युद्धं तया देव्यासुरद्विषां शस्त्रास्त्रैर्बहुधा मुक्तैरादिपीतदिगन्तरं महिषासुरसेनानी चिक्षुराख्यो महासुराः युयुधे चामरश्चान्यै चतुरङ्गाबलान्वितः रथानामयुते षड्भिः उदग्राख्यो महासुरः अयुध्यतायुतानां च सहस्रेण महाहनुः पञ्चाशद्भिश्च नियुतैः असिलोमा महासुराः अयुतानां सते षड्भिर्बाष्कलयुयुधे रणे गजवाजिसहस्रोघैरनेकैः परिवारितः वृतो रथानां कोट्या च युद्धे तस्मिन्न युध्यत विडालाख्ययुतानां च पञ्चाशद्भिर्थायुतैः युयुधे संयुगे तत्र रथानां परिवारितः अन्ये च तत्रायुतसो रथनागहयैर्वृताः युयुधो संयुगे देव्या सह तत्र महासुराः कोटिकोटिसहस्रैस्तु रथानां दन्तिनां तथा हयानां च वृतो युद्धे तत्राभून्महिषासुरः तोमरैर्भिन्दिपालैश्च शक्तिभिर्मुसलैस्तथा युयुधो संयुगे देव्या खड्गैः परशुपट्टिशैः केचिच्च चिक्षुपुः शक्तिः केचित् पाशांस्तथा परे देवीं खड्गप्रहारैस्तु ते तां हन्तुं प्रचक्रमुः सापि देवि ततस्तानि शस्त्राण्यस्त्राणि चण्डिका
लीलयैव प्रचिच्छेद निजशस्त्रास्त्रवर्षिणी अनायस्तानना देवी स्तूयमाना सुरर्षिभिः मुमुचासुरदेहेषु शस्त्राण्यस्त्राणि चेश्वरी सोऽपि क्रुद्धोद्धुतसुतो देव्या वाहनकेसरी सचरासुरसैन्येषु वनेष्वीव हुतासनः निःश्वसान्मुमुचेयाश्च युध्यमाना रणेऽम्बिका त एव सद्यसम्भूता गणाशतसहस्रशः युदुस्ते परशुभिः बिन्दिपालासि पट्टिशैः नाशयन्तु सुरगणान् देवी शक्त्युपबृंहिताः अवादयन्तपट्टाहान् गणाशङ्खस्तथा परे मृदङ्गाश्च तथैवान्ये तस्मिन् युद्धमहोत्सवे ततो देवी त्रिशूलेन गदया शक्तिवृष्टिभिः खड्गादिभिश्च शतशो निजघानमहासुरान् पातयामास चैवान्यान् घण्टस्वनविमोहितान् असुरान् भुवि पाशेन पद्वा चान्यानकर्षयत् केचिद्विधा कृतास्तीक्ष्णैः खड्गपास्तैस्तथा परे विपोथिता निपातेन गदया भुवि शेरते वेमुश्च केचिदुधिरं मुसलेन वृषं हताः केचिन्निपतिता भूमौ भिन्ना शूलेन वक्षसि निरन्तरा सरौघेण केताः केचिद्रणाजिरे सेनानुकारिणः प्राणान् मुमुचुस्त्रीदशार्दनाः केषाञ्चित् बाहवश्चिन्ना छिन्नग्रीवास्तथा परे शिरांसि पेतुरन्येषाम् अन्ये मध्ये विदारिताः विच्छिन्नजङ्गास्त्वपरे पेतुरुर्व्यां महासुराः एकबाह्वक्षिचरणाः केचिद्देव्या द्विधा कृताः छिन्नेऽपि चान्यशिरसि पतिताः पुनरुत्थिताः कबन्धायुधुर्देव्या गृहीता परमायुधाः न नृतुश्चापरे तत्र युद्धे तूर्यलयाश्रिताः कबन्धाच्छिन्नशिरसः खड्गशक्तिष्टिपाणयः तिष्ठतिष्ठेति भाषन्तो देवी मन्ये महासुराः पातितैरथनागास्वै रसुरैश्च वसुन्धरा अगम्या सा भवत्तत्र यत्राभूत्स महारणः शोणितौगा महानद्यः सद्यत्तत्र प्रशुश्रुवुः मध्ये चासुरसैन्यस्य वाराणासुरवाजिनां क्षणेन तन्महासैन्यम् असुराणां तथाम्बिका निन्यक्षयं तथा वह्निः ऋणादारुमहाचयं स च सिंहो महानाद मुत्सृजन्धुतकेसरः शरीरेभ्यो मरारीणाम् असुनीव विचन्वते देव्या गणैश्च तैस्तत्र कृतं युद्धं महासुरैः यथैषां तुतुषुर्देवाः पुष्पवृष्टिमुचो दिवि देव्या गणैश्च तैस्तत्र कृतं युद्धं महासुरैः यथैषां तुतुषुर्देवाः पुष्पवृष्टिमुचो दिवि ॐ इति श्रीमार्कण्डेयपुराणे सावर्णिके मन्वन्तरे देवी महात्म्ये महिषासुरसैन्यवधो नाम द्वितीयोऽध्यायः देव्यार्पणमस्तु। ॐ अथ तृतीयोऽध्यायः। ॐ उद्यद्भानुसहस्रकान्तिमरुणक्षोमां शिरोमालिकां रक्तालिप्तपयोधरां जपवटीं विद्यामभीतिं वरम् हस्ताब्जैर्दधतीं त्रिनेत्रविलसद्वक्त्रारविन्दश्रियं देवीं बद्धहिमां सुरत्नमुकुटां वन्दे रविन्दस्थिताम्। ॐ ऋषिरोवाच निहन्यमानं तत्सैन्यम् अवलोक्य महासुरः सेनानीश्चेक्षुरः कोपात् ययौ युद्धमथाम्बिकां स देवीं सरवर्षेण ववर्ष समरेशुरः यथा मयरुगिरे शृङ्गं तोयवर्षेण तोयदः तस्य छित्त्वा ततो देवी लीलयैव सरोत्करान् जगान तुरगान् बाणैर्यन्तारं चैव वाजिनां
चिच्छेद च धनुस्सद्यो ध्वजं चाति समुच्छ्रितं विव्याध चैव गात्रेषु छिन्नधन्वानमासुगैः सच्चिन्नधन्वा विरथो हताशो हतसारथिः अभ्यधावत तां देवीं खड्गचर्मधरोऽसुरः सिंहमाहत्य खड्गेन तीक्ष्णधारेण मूर्धनि आजघानभुजे सव्ये देवीमप्यतिवेगवान् तस्या खड्गभुजं प्राप्य पफालनृपनन्दन ततो जग्राहशूलं स कोपादूरणलोचनः चिक्षेप च ततस्तत्तु भद्रकाल्यां महासुरः जाज्वल्यमानं तेजोभिः रविबिम्बमिवाम्बरात् दृष्ट्वा तदा पतच्छूलं देवी शूलमुमञ्चत तच्छूलं स तथा तेन नीतं स च महासुरः हते तस्मिन् महावीर्ये महिषस्य चमूपतौ आजगाम गजारूढ चामरस्त्रिदशार्दनः सोऽपि शक्तिं मुमोचाथ देव्यास्तामम्बिकाद्रुतं हुङ्काराभिहतां भूमौ पातयामास निष्प्रभां भग्नां शक्तिं निपतितां दृष्ट्वा क्रोधसमन्वितः चिक्षेपः चामरशूलं बाणैस्तदपि स्वाच्छिनत् ततः सिंहः समुत्पत्य गजकुम्भान्तरे स्थितः बाहुयुद्धेन युयुधे तेनोच्चैस्थितसारिणा युध्यमानौ ततस्तौ तु तस्मान्नागान्महीं गतौ युयुधातेति संरब्धौ प्रहारैरतिदारुणैः ततो वेगात्खमुत्पत्य निपत्य च स्मृगारिणा करप्रहारेण शिरः चामरस्य पृथक् कृतम् उदग्रश्चरणे देव्या शिलावृक्षादिविर्हतः दन्तमुष्टितलैश्चैव करालश्च निपातितः देवी क्रुद्धा गदापातैः चूर्णायामास चोद्धतं वास्कलं भिन्दिपालेन बाणैस्ताम्रं तथान्धकम् उग्रास्यमुग्रवीर्यं च तथैव च महाहनुं त्रिनेत्रा च त्रिशूलेन जगान परमेश्वरी बिडालस्यासि नाकायात् पातयामास वैशिरः दुर्धरं दुर्मुखं चोभौ स्वरैर्निन्येयमक्षयम् एवं सङ्क्षीयमाणे तु सैन्ये महिषासुरः माहिषेण स्वरूपेण त्रासयामास तान् गणान् कांश्चित् कुण्डप्रहारेण पूरक्षेपैस्तथा परान् लाङ्गुलात्ताडिताश्चान्या शृङ्गाभ्यां च विदारितान् वेगेन कांश्चिदपरान् नादेन भ्रमणेन च निःश्वासपवनेनान्यान् पातयामास भूतले निपात्य प्रमथानीकम् अभ्यधावत सोऽसुरः निपात्य प्रमथानीकम् अभ्यधावत सोऽसुरः सिंहं हन्तुं महादेव्याः कोपं चक्रे ततोऽम्बिका सोऽपि कोपान् महावीर्यः क्षुरक्षुण्णमहीतलः शृङ्गाभ्यां पर्वतानुश्च चिक्षेप च ननाद च वेगभ्रमणविक्षुण्ण महीतस्य व्यसीर्यत लाङ्गुलेत्नाहताश्चाभिः प्लावयामास सर्वतः दूतशृङ्गविभिन्नाश्च खण्डं खण्डं ययुर्घनाः श्वासानिलास्तसतसो निपितेर्नुभसोचलाः इति क्रोधसमाध्माता मापतन्तं महासुरं दृष्ट्वा सा चण्डिका कोपं तद्वधाय तदाकरोत् सा क्षिप्त्वा तस्य वैपासं तम्बबन्ध महासुरं तत्याज महिमाहिषं रूपं सोऽपि बद्धो महामृदे ततः सिंहो भवेत् सद्यो यावत् तस्याम्बिका शिरः छिनत्ति तावत् पुरुषः खड्गपाणिरदृश्यत तत एवासु पुरुषं देवी चिच्छेदसायकैः तं खड्गचर्मणा सार्धं ततः सोऽभून्महागजः करेण च महासिंहं तञ्च कर्षजगर्ज च कर्षतस्तु करं देवे खड्गेन निरकृन्त्यत ततो महासुरो भूयो माहिषं स्थितः तथैव क्षोभयामास त्रैलोक्यं सचराचरं ततः क्रुद्धा जगन्माता चण्डिकापानमुत्तमं पपौ पुनः पुनश्चैव जाहासारुणलोचना ननर्दश्चासुरस्योऽपि बलवीर्यमधोद्धतः विषाणाभ्यां च चिक्षेप
चण्डिकां प्रतिभूधरान् सा च तान् प्रहितास्तेन चूर्णयन्ती सरोत्करैः उवाच तं मदोद्धूत मुखरागाकुलाक्षरं देव्युवाच गर्ज गर्ज क्षणं मूढ मधु यावत् पिबाम्यहं मया त्वयि हतेऽत्रैव गर्जस्यन्त्यासु देवता ऋषिरुवाच एवमुक्ता समुत्पत्य सारूढा तं महासुरं पादेनाक्रम्य कण्ठे च शूलेनैनमताडयत ततः सोऽपि प्रदाक्रान्त तया निजमुखात् ततः अर्धनिष्क्रान्त एवासीत् देव्या वीर्येण संवृतः अर्धनिष्क्रान्त एवासौ युद्धमानो महासुरः तया महासिना देव्या तिरच्छित्वा निपातितः ततो हाहाकृतं सर्वं दैत्यसैन्यं ननाशतत प्रहर्षं च परं जग्मुः सकला देवतागणाः तुष्टुपुस्तां सुरा देवीं सह दिव्यैर्महर्षिभिः जगुर्गन्धर्वपतयो ननृतुश्चाप्सरो गणाः तुष्टुपुस्तां सुरा देवीं सह दिव्यैर्महर्षिभिः जगुर्गन्धर्वपतयो ननृतुश्चाप्सरो गणाः ॐ इति श्रीमार्कण्डेयपुराणे सावर्णिके मन्वन्तरे देवी महात्म्ये महिषासुरवधो नाम तृतीयोऽध्यायः। ॐ श्रीदेव्यार्पणमस्तु। ॐ श्रीजगदम्बिकार्पणमस्तु।